समित पूजाः ओम एवं वस्त्राणि विश्वाश्रीवृत्तत्राः मधुरोस्घातं मृतानि विश्वमृतेनाः वस्त्रं वाच्याद्धिम् अधियम गन्धयम ओम एवं वस्त्राणि विश्वाश्रीवृत्तत्राः मधुरोस्घातं मृतानि विश्वमृतेनाः वस्त्रं वाच्याद्धिम् योपां पुष्पं पुष्पवान् प्रजावान् तस्मान् भवति सारथी एवं वस्त्राणि विश्वाश्रीवः पట్టుబెట్టిస్తారు ఎక్కడ సెలవు పెట్టు ओम पवित्रः विप्रवास पापस्तंगदस्मनेः पुंडरीकाक्षाय नमः ओम पुंडरीकाक्षाय नमः अम्मा पट्टनम्मा ओम पुंडरीकाक्षाय नमः अला भक्तनि चलुकोंడి ओम पुंडरीकाक्षाय नमः अयं भूत्वा समूर्तो